भूममापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं वन्दे नाम्पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् ॐ नमः प्रणवार्धाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ॐ अथ श्री शिवसहस्रनाम स्तोत्रम्। ॐ स्थिरः स्थाणुः प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्याता सर्वः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतारप्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् कचरो गोचरोर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषप्रच्छन्ना सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो नीललोहितः पवित्रञ्च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूता आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रः सूर्यस्य नित्येतुर्ग्रहो गहपतिर्वरः आद्यन्तलयकर्ता च मृगपाणार्पणो नगः महातपा घोरतपा अधीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपतिर्दिग्वासा काम एव च मन्त्रवित्परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो दन्वी बाणहस्तः कपालवान् असनिः शतघ्नी खड्गी पट्टसी चायुधी महान् सृहवस्तस्वरूपश्च तेजस्कोजस्करो निधिः उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुदीर्णः कृष्ण एव च सुगालरूपसिद्धार्थो मृडः सर्वः शुभङ्करः गङ्गाधारी कपद्यपि ऊर्ध्वनेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्तनः त्रिजडश्चीरवासश्च रुद्रः सेनापतिर्विभुः नक्तञ्चरो हश्चरश्च तिग्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च व्याघ्रचर्माम्बरावृतः कालयोगी महानाथः सर्वकामश्चतुष्पदः निशाचरप्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः सर्वप्रियो नित्यकर्तो नर्तकः सर्वलालसः महाघोरत्तपासूरो नित्यो नीहो निरादयः सहस्रहस्तो विजयो व्यवसायो ह्यतीन्द्रितः अमर्षणो मर्षणात्मा यज्ञः कामनाशकः दक्षयागापह्यारी च सुसहो मध्यमस्तदा तेजोपहारी बलः मुदितोर्धोजितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधो उक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञ संयुगापीडवाहनः तीक्ष्णतापश्च हर्यस्वा सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः हुताशन सहायश्च प्रशान्ताश्च हुताशनः उग्रतेजा महातेजा जिन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखमुण्डी जटिज्वाली मूर्तिगो मूर्तगो बली वैष्णव प्रजवीताली खेली कालत्रिकण्टकः
नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुर्विभागः सर्वतोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मेघजो बलचारी च महीचारी स्तुतस्तदा सर्वतुर्यविनोदी च सर्ववाज्यपरिग्रहः व्याळरूपो गुहावासी ग्रहमालीतरङ्गवित् त्रिकालदृक्सर्वा कर्मबन्धविमोचनः बन्धनस्त्वसुरेन्द्राणां युधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासा सर्वः साधुनिषेवितः प्रस्कन्दनो विभागज्ञो चतुल्यो यज्ञभागवित् सर्ववासः सर्वचारी दुर्वासा वासवोमरः हैमो हेमकरो यज्ञः सर्वधारीधरोत्तमः लोहिताक्षो महाक्षो विशारदः संग्रहो निग्रहः कर्ता सर्पचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सबलो बलरूपभृत् सर्वकामप्रदश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपतो ह्यवसः खगः रौद्ररूपोऽंशुरादित्यो बहुरश्मिः सुवर्चसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरो करः मुनिरात्मा निरालोका सभङ्गश्च सहस्रदः प्लक्षी च प्लक्षरूपश्च अतिदीप्तो विशाम्पतिः कामो ह्यस्वत्थोर्दयकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणमुखः सिद्धयोगी महर्षिश्च सिद्धार्थसिद्धसाधकः भिक्षुश्च भिक्षरूपश्च विपणो मृदरव्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विस्रम्भो चमूस्तम्भन एव च वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रितपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशानः ईश्वरः कालो निशाचारी पिनाकभृत् निमित्तस्थो निमित्तञ्च नन्दिर्नान्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः मगहारी निहन्ता च कालो ब्रह्मपितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता आध्यात्मानुगतो बलः इतिहासः सकल्पश्च गौतमोऽधनिशाकरः दम्भो ह्यदम्भो वैदम्भो वश्यो वश्चकरक्कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवान् शक्त एव च नीतिर्ह्यनीतिशुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसाद सुस्वप्नो दर्पणो